श्रीशङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि त्रिसंयं यपटे नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परं विद्यार्थीलभते विद्याम् धनाति लभते धनं विद्यार्थिलभते विद्यां धनार्ति लभते धनं पुत्रादि लभते पुत्रान् मोक्षादि लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः स लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रम् श्रीशेङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाचं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि त्रिसंध्यं यपटे नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परं विद्यार्थीलभते विद्यां धनार्तिलभते धनं विद्यार्थीलभते विद्यां धनार्ति लभते धनं पुत्रार्थ लभते पुत्रान् मोक्षादि लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे शेङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रं सम्पूर्णम् ॐशेङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाचं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननम् द्वादशैतानि नामानि त्रिसंयम्य पटे नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परं विद्यार्थीलभते विद्यां धनार्तिलभते धनं विद्यार्थीलभते विद्यां धनार्तिलभते धनम् पुत्रादि लभते पुत्रान् मोक्षादि लभते गतिम्, जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः लिखित्वा यः समर्पयेत् तस्य विद्या बवे सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रं सम्पूर्णम् ॐ शङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुष्कामाधसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमन्तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसंयम्य पटे नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परं विद्यार्थीलभते विद्यां धनार्ति लभते धनम् विद्यार्थी लभते विद्यां धनार्ति लभते धनं पुत्रादि लभते पुत्रान् मोक्षादि लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः स लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे शङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रं सम्पूर्णम् ओ श्रीशङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामाधसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमन्तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसंयम्य पटे नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परं विद्यार्थीलभते विद्यां धनार्ति लभते धनम् विद्यार्थी लभते विद्यां धनार्ति लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थि लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः स लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे शङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रं सम्पूर्णम् ओ श्रीशङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमन्तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसंयं यपटे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थीलभते विद्यां धनार्ति लभते धनम् विद्यार्थी लभते विद्यां धनार्ति लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थ लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः स लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे शङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रं सम्पूर्णम् ओ शङ्कटनाशनगणेशस्तोत्रं नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि त्रिसंध्यं यपटे नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परं विद्यार्थीलभते विद्यां धनार्ति लभते धनम् विद्यार्थी लभते विद्यां धनार्ति लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थ लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः स लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे शङ्कटनाशनं नाम गणेशद्वादशनामस्तोत्रं सम्पूर्णम्